ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य प्रकरणस्य इत्याख्यस्य ग्रन्थस्य तद्धितप्रकरणस्य छयद्विधिप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं विभाषा हविरपूपादिभ्यः। तत्र हविर्वाचकाः ये शब्दाः तेभ्यः, पुनश्च अपूपादिगणे पठिताः वर्तन्ते ये शब्दाः तेभ्यः विकल्पेन तत्र यत् इति प्रत्ययः भवति, पक्षे छप् प्रत्ययोऽपि भवति इति पठितं। यत् प्रत्यये पक्षे आमीक्ष्यं दधि इति रूपं साधितं, छप् प्रत्यये पक्षे तावत् आमीक्षीयम् इति रूपम् अपि अस्माभिः दृष्टम्। तदनन्तरम् अपि च तस्मै हितम् अथवा प्राक्रीतीयेषु अर्थेषु इति वा तत्र अस्माभिः अवगन्तव्यं भवति। ततः तत्र अग्रिमं सूत्रम् अस्माभिः पठितं तस्मै हितम् इति। तस्मै हितम् इत्यस्मिन् अर्थे प्राक्रीतीयेषु नैव, तस्मै हितम् इत्यस्मिन् अर्थे तत्र अस्मिन् छयतोः अधिकारे ये ये प्रत्ययाः येभ्यः तावता विहिताः वर्तन्ते ते यथा योग्यं प्रवर्तन्ते। यथा वत्सेभ्यः हितः वत्सीयः गोधुक् इति रूपं तत्र साधितं। शङ्कवे हितं शङ्कव्यं दारु, शङ्कु इति उकारान्तः इति कृत्वा उगवादिभ्यो यत् इत्यनेन यत् इति प्रत्ययः विहितः, अतः शङ्कव्यम् इति रूपं तत्र च अस्माभिः साधितं। समीचीनं। ततः तत्र शरीरावयवाद्यते इति अग्रिमं सूत्रम् अस्माभिः पठितं। शब्दः यः तस्मात् यत् इति प्रत्ययः भवति, तत्र तदेव प्राक्रीतीयेषु अर्थेषु अथवा तदेव सद्यः एव अर्थः यः पठितः तस्मै हितम् इति। अयमपि अर्थः प्राक्रीतीयेषु एव अन्तर्भवति। नाम तेन क्रीतम् इत्यतः पूर्वं प्राक्रीताच्छः इति खलु पठितम्। अतः तदनन्तरं तत्र वार्तिकमेकं नस् नासिकायाः इति पठितं। नस्यम् इति रूपं साधितं, नासिका इति शब्दस्य स्थाने नस् इति आदेशः भवति इति अस्माभिः दृष्टं। तत्सन्दर्भे व्याख्यायां भाष्ये वार्तिकस्य स्वरूपं कथं वर्तते तदपि दृष्टम्। तदनन्तरं शीर्ष इति शब्दस्य स्थाने शीर्षन् इति आदेशविधायकं सूत्रं पठितं। ये च तद्धिते इति, यादौ तद्धिते परे शीर्षशब्दस्य शीर्षन्नादेशः स्यात् इति तस्य अर्थः दृष्टः। शीर्षण्यः इति रूपं च तत्र साधितं। तदनन्तरं तत्र प्रत्युदाहरणानि दृष्टानि। वाकेशेषु इति वार्तिकं दृष्टं। तेन विकल्पेन शीर्षन्नादेशः यति परतः क्रियते। शीर्षण्याः शीर्षस्याः वा केशाः इति, नाम शिरसे हिताः एते केशाः इति रूपद्वयम् इदमपि साधितं। तदनन्तरम् अतिशीर्ष इति वाच्यम् इत्यपि वार्तिकम् अस्माभिः पठितम्। अपि च तत्र अजादौ तद्धिते शिरसः शीर्षादेशः इति तस्य अर्थः दृष्टः। स्थूलशिरसिदं स्थूलशीर्षम् इति च रूपं तत्र अस्माभिः साधितं। तदनन्तरं खलयवमाशतिलवृषब्रह्मणश्च इति रूपम् अस्माभिः तत्र इति सूत्रम् अस्माभिः तत्र पाठितं। नाम एभ्यः शब्देभ्यः तस्मै हितमित्यस्मिन् अर्थे यत् प्रत्ययः भवति, खलाय हितं खल्यं, यवेभ्यो हितं यौव्यं, माषेभ्यः हितं माष्यं, तिल्यं, वृष्यं, ब्रह्मण्यम्, अपि च
चकारस्य अनुक्तसमुच्चयार्थकत्वात् रथ्या इत्यपि रूपं तत्र साधितम्। ततश्च अजाविभ्यां थ्यन् इति रूपम् इति सूत्रं पठितम्। अजा अपि च अवि इति आभ्यां शब्दाभ्यां तत्र थ्यन् इति प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। किञ्च तत्र अजा इति स्त्रीलिङ्गादपि अयं प्रत्ययः भवति। लिङ्गविशिष्टपरिभाषासामर्थ्यात् तत्र पुंवदभावे च अजथ्य इति सिद्धं भवति। यूथिः इति तत्र स्त्रियां भवति विशेष्यपदमिति कृत्वा टापि सति अजथ्या इति रूपम् अपि साध्यते। एवमेव पक्षे अविथ्या नैव, द्वितीयं रूपम् अविथ्या, शब्दात् तत्र अविभ्यः हितम् अथवा हिता इत्यस्मिन् अर्थे तत्र थ्यनि सति तापि च सति अविथ्या इति रूपं भवति। अपि च स्त्रीत्वं तत्र लोकात् स्वीक्रियते इति च व्याख्यात्र तत्र उक्तम्। तदनन्तरं तत्र अस्माभिः एतावानेव विशेषः गते पाठे पठितः। एतावन्त्येव सूत्राणि तत्र पठितानि। अयं च पाठः छयद्विधिप्रकरणस्य द्वितीयः पाठः प्रवृत्तः। अधुना तावत् तृतीयः पाठः छयद्विधिप्रकरणस्यास्य भवति तत्र आरब्धः। तत्र अग्रिमं सूत्रम् अस्माभिः पठ्यते। अग्रिमं सूत्रं वर्तते एवम्। सूत्रं भवति आत्मन् विश्वजनभोगोत्तरपदात् खः इति अस्ति। तत्र आत्मन् विश्वजनभोगोत्तरपदात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। द्वितीयं पदं तु अत्र खः इति भवति। प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र आत्मा च विश्वजनाश्च भोगोत्तरपदञ्च। आत्मा विश्वजनभोगोत्तरपदं समाहारद्वन्द्वः भवति। तस्मात् आत्मन् विश्वजनभोगोत्तरपदात् इत्येवं रीत्या तत्र पञ्चम्यन्तं समाहारद्वन्द्वात् इदं पदं भवति। समाहारद्वन्द्वात् पञ्चम्याम् इदं पदं भवति। विश्वजनाः, विश्वे जनाः विश्वजनाः, अथवा विश्वः जनः विश्वजनः, एवं खलु। विश्वशब्दः सर्वादिगणे पठ्यते, तस्य अर्थं च वयं जानीमः, एवं खलु। भोगः उत्तरपदं यस्य, सः भोगोत्तरपदः कश्चन शब्दः, अथवा तत् भोगोत्तरपदं शब्दस्वरूपं। तस्मात् भोगोत्तरपदात् इत्येवं रीत्या तत्र विगृह्यते। समीचीनम्। ततः सूत्रार्थः कर्तव्यः। तदर्थं किं किम् अत्र अनुवर्तते तद् द्रष्टव्यं। तस्मै हितम् इत्यनुवर्तते। प्रत्ययः, परश्च, ज्ञाप्रातिपदिकात् तद्धिताः, एतेषां च सूत्राणाम् अनुवर्तनं वर्तते। ततः मूलं यदि पश्यामः, तत्र अस्य अर्थादिकं किमपि नोक्तं। साक्षात् अग्रिमं सूत्रम् उपादाय ततः परं तत्र उदाहरणानि उक्तानि वर्तन्ते। व्याख्याता किं कथयति तत् पश्यामः। सः सूत्रार्थं कथयन् अस्ति। आत्मन् विश्वजन भोगोत्तरपदा एभ्यः, एतेभ्यः शब्देभ्यः
हितम् इत्यर्थे खः स्यादित्यर्थः। नाम हितम् इत्यस्मिन् अर्थे खप् प्रत्ययो भवति इति अस्य अर्थः भवति। सम्यक्। ततः अग्रे गच्छति आत्मनीनम् इत्युदाहरणं वक्ष्यति। अग्रे वक्ष्यते आत्मनीनं। सम्यक्। तत्र आत्मन् इति शब्दात् ख प्रत्ययः भविष्यति एतेन सूत्रेण। आत्मन् ख इति। सम्यक्। तत्र यः ख प्रत्ययः तस्य खकारस्य ईनादेशः आयने ईनि यः फडखजः प्रत्ययादीनाम् एवं खलु। अतः आत्मन् ईन इति। आत्मन् ईन इत्यवस्थायां तदेव कथयति व्याख्यातारं पश्यन्तु। तत्र टिलोपे प्राप्ते नाम टेर् लोपस्तत्र प्राप्तो भवति एवं खलु। अतः तत्र टिलोपः केन नस्तद्धिते एवं खलु। नकारान्तस्य भस्य टेर् लोपः स्यात् तद्धिते परतः, सा च स्थितिः अत्र वर्तते एव। अतः आत्मन् इत्यत्र अन् इत्यस्य लोपः यदि जातः तर्हि आत्मनीन इति प्रयोगः सेत्स्यति वा न खलु। आत्मीन इति रूपं सेत्स्यति, तत्तु अनिष्टम्। तर्हि अत्र टेर् लोपः यथा न स्यात् तदर्थमेव सूत्रमस्ति उच्यमानं। सूत्रं च किम्? आत्माध्वानौखे इति षष्ठाध्यायस्थं सूत्रं, षाष्ठम् इदं सूत्रं। षष्ठाध्यायस्य चतुर्थपादस्य 9षष्ट्युत्तरशततमं सूत्रं भवति। आत्मा च अध्वा च प्रथमं पदं भवति आत्माध्वानौ एवं खलु। प्रथमाविभक्तेः द्विवचनान्तं तद् भवति। तत्र विग्रहः इत्थमुच्यते आत्मा च अध्वा च आत्माध्वानौ इतरेतरयोगद्वन्द्वस्समासो भवति एवं खलु। खे इति तु सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनान्तं भवति। द्वे पदे अस्मिन् सूत्रे भवतः प्रकृतसूत्रं प्रति प्रकृत्यैकाच् इत्यस्मात् सूत्रात् प्रकृत्या इत्यनुवर्तते। सम्यक्। ततः व्याख्यातारं पश्यन्तु। प्रकृत्यास्त इति मूले पश्यन्तु, सूत्रार्थं पश्यन्तु। मूले एतौ खे प्रकृत्या स्तः। नाम एतौ कौ आत्मन् शब्दः, अध्वन् इति च शब्दः। सम्यक्। यदि एताभ्यां परतः खप् प्रत्ययः भवति तदा अनयोः प्रकृतिभावः भवति। तन्नाम टेर् लोपादिकं न भवति। यथा स्तः तथैव तिष्ठत एतौ एवं खलु। अतएव तत्र उक्तं, नाम तदेव तत्र तिलोपे प्राप्ते नाम टेर् लोपः तत्र प्राप्तः, सम्प्राप्तो भवति। नैव सूत्रार्थे प्रविष्टाः वयं। प्रकृत्यास्तः अग्रे कथयति प्रकृत्यैकाच् इत्यतस्तदनुवृत्तेरिति भावः। नाम प्रकृत्यास्तः इत्यत्र प्रकृत्या इत्यर्थः कुतः लभ्यते इति चेत् प्रकृत्यैकाच् इत्यतः लभ्यते। सम्यक्। ततश्च तत्र व्याख्यात्रा तु अग्रिमः विषयः उच्यमानः वर्तते। आदौ वयम् उदाहरणानि पश्यामः। पश्यन्तु मूले आत्मने हितम् आत्मनीनम् तदेव आत्मन ईन एतावत्पर्यन्तं वयम् आगताः एव आस्म। तत्र नस्तद्धिते इत्यनेन लोपप्राप्तिः दर्शनीया। ततश्च आत्माध्वानोङ्खे इत्यनेन तत्र लोपं प्रबाध्य प्रकृतिभावः एव वक्तव्यः। अतः आत्मनीन इति रूपं तत्र साधनीयम्। तदनन्तरं विश्वजनीनम् इति तस्य विग्रहः कथं? विश्वस्मै हितम् एवं खलु, अथवा विश्वेभ्यः हितं, विश्वेभ्यः जनेभ्यः हितं। विश्वशब्दः सर्वशब्दवाचकः एवं खलु। तत्रापि विश्वजनशब्दात् खप् प्रत्ययः विश्वजन ईन
यस्येति चैतन्येन अलोपः विश्वजन ईन विश्वजनीन सुप्रत्ययः अं पूर्वरूपं च विधाय विश्वजनीनम् इति रूपं सिद्धं भवति। सम्यक्। अग्रे तत्र उच्यते वचनं पश्यन्तु। कर्मधारयादेवेष्यते। कर्मधारयादेव अत्र इष्यते। व्याख्याता तत्र कथयति विश्वजनशब्दादिति शेषः। विश्वजनशब्दात् खप्रत्ययश्चेत् तर्हि तत्र विश्वजनशब्दे कर्मधारयः एव अपेक्षितः समासः, न तु अन्यः। समीचीनम्। तदेव च उक्तं विश्वजनशब्दात् इति शेषः। व्याख्याता कथयति अत्र व्याख्यानमेव शरणम् इति। अत्र व्याख्यानमेव शरणं भवति। नाम विश्वजनशब्दात् अयं खप्रत्ययः तस्मै हितमित्यस्मिन् अर्थे विश्वजनशब्दे कर्मधारयः यदि वर्तते, विश्वे च ते जनाश्च इत्येवं कर्मधारयः एव अपेक्षितः विश्वजन इति शब्दे, तथा एव, अन्यथा न। समीचीनम्। ततः तत्र अग्रे कथयति, मूले पश्यन्तु। षष्ठी तत्पुरुषात् बहुव्रीहेश्च छ एव। यदि षष्ठी तत्पुरुषः आश्रितः, कथं? विश्वस्य जनाः, विश्वजनाः, बहुव्रीहिः, विश्वः जनः येषाम् अथवा यस्य, सः विश्वजनः, एवं रीत्या अत्र षष्ठी तत्पुरुषः बहुव्रीहिः वा आश्रितः, तदा तु च प्रत्ययः एव भवति इति तत्र अतः कथयति। मूले पश्यन्तु, व्याख्यायां पश्यन्तु। विश्वजनीयम् इति कथयति। नाम छ प्रत्ययः एव भवति। नाम छ प्रत्ययान्तं रूपविषये कथयन् अस्ति। कथयति विश्वस्य जनः विश्वजनः साधारणः वैद्यादिः। षष्ठी तत्पुरुषपक्षे विग्रहं दर्शयन् अस्ति व्याख्याता। नाम विश्वस्य जनः विश्वजनः कः? कश्चन वैद्यादिः। अत्र कर्मधारयः नास्ति। एवं खलु, वैद्यादिः सर्वस्यापि जनः भवति, अतः तेन सर्वस्यापि उपचारः कर्तव्यः भवति। तस्य यः कोऽपि शत्रुर्नास्ति मित्रं न भवति इति वैद्यधर्मः। शत्रोरपि उपचारः अपि च मित्रस्य वा उपचारः। अतः सः साधारणतया सर्वस्यापि जनः भवति। बहुव्रीहि पक्षे कथयति विग्रहं विश्वः जनः यस्य इति बहुव्रीहिर्वा तस्मै हितम् इति विग्रहः। नाम उभाभ्यामपि समासाभ्याम् अथवा समासद्वयनिष्पन्नादपि प्रकृते छ प्रत्ययः एव प्राकृताच्छ इति औत्सर्गिकः छ प्रत्ययः एव। यदि तु कर्मधारयः तदा एव आत्मनविश्वजन इत्यादिना ख प्रत्ययः तत्र कर्तव्यः इति भावः। सम्यक्। अग्रे कथयति पञ्चजनीनमिति व्याख्याता। तत्र मूले वार्तिकम् अस्ति, तस्य इदम् उदाहरणं। वार्तिकं किम् अस्ति? पञ्चजनादुपसङ्ख्यानम्। एवं खलु, पञ्चजनात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। उपसङ्ख्यानम् इति च द्वितीयं पदम् अत्र भवति। कोऽर्थः? पञ्चजन इति शब्दादपि खप्रत्ययस्य विधानं कर्तव्यम्। कस्मिन् अर्थे? तस्मै हितम् इत्यस्मिन् अर्थे। तत्र व्याख्याता कथयति ब्राह्मणक्षत्रियवैश्यशूद्राश्चत्वारः वर्णाः रथकारजातिश्च इत्येते पञ्चजनाः। ब्राह्मणक्षत्रियवैश्यशूद्राः एते चत्वारः वर्णाः, अपि च रथकारजातिश्च। एवं खलु, प्रायः तत्र रथं करोति इति रथकारः। समाजे रथानां निर्माणं करोति इति तादृशाः अपि जनाः पञ्चमे तत्र स्थाने परिगण्यन्ते।
यदि कस्याञ्चित् विशिष्टायां विवक्षायां तर्हि ते पञ्चजनाः इति उच्यन्ते। पञ्चजनशब्दस्य निर्माणाय तु कदाचित् समाहारः आश्रयणीयः स्यात् इति भाति वा न वा? समाहारः कुतः इति चेत् तद् पञ्चानां जनानां समाहारः पञ्चजनं यद्यपि तत्र अकारान्तोत्तरपदौ द्विगुः स्त्रियामिष्टः इति अस्माभिः पूर्वं पठितं वर्तते। अतः पञ्चजनी इति स्यात्, परन्तु पात्राद्यन्तत्वान्न इत्यपि तस्य निषेधोऽपि पठितः। तर्हि यदि पञ्चजनमेव शब्दः तर्हि तत्र पात्रादिगणजनशब्दस्य अन्तर्भावं कृत्वा प्रकृते स्त्रीत्वस्य अपायः वक्तुं शक्यते। अतः नपुंसकलिङ्गे एव अयं समाहारः पञ्चपात्रम् इत्यादिवत् समाधातुं शक्यः अथवा वक्तुं शक्यः। यतः पञ्चजनशब्दस्तु कथञ्चिदपेक्षितः अथवा प्रकारान्तरेण पञ्चजनशब्दनिर्माणाय न समासाय काचित् युक्तिः स्यात् तर्हि सा वा द्रष्टव्या। समीचीनं। तर्हि पञ्चजन इत्यस्मात् शब्दात् प्रकृते पञ्चजनादुपसङ्ख्यानम् इत्यनेन वार्तिकेन खप्रत्ययः पञ्चजन ख पञ्चजना तत्र पञ्च एवं पञ्चजनेभ्यः हितम् इति वा समाहारश्चेत् तर्हि तु जनाय हितम् इति वा वक्तव्यम्। अतः पञ्चजन इत्यस्मात् शब्दात् खप्रत्ययः सति ईनादेशः पञ्चजन् यस्य चेत्यनेन अलोपः पञ्चजन् ईन पञ्चजनीन सुप्रत्ययः सुस्थाने अं पूर्वरूपं च विधाय पञ्चजनीनम् इति रूपं भवति सिद्धम्। समीचीनम्। इति एतावान् विशेषः अस्मिन् वार्तिके वर्तते। अग्रे अत्र पुनः एकं वार्तिकं वर्तते। तच्च एवं सर्वजनाठ्ठञ्च सर्वजनाठ्ठञ्खश्च सर्वजनाठ्ठञ् प्रत्ययः अपि भवति खञ् प्रत्ययोऽपि भवति इति भावः। सर्वजनात् इति पञ्चम्यन्तं, ठञ् इति प्रथमान्तं, खञ् इति प्रथमान्तं, च इति च अव्ययपदं भवति। सम्यक्। व्याख्याता कथयति वक्तव्यतिशेषः इति। सर्वजन इत्यस्मात् शब्दात् ठञ् प्रत्ययः वक्तव्यः। सम्यक्। अग्रे उच्यते समानाधिकरणादिति वक्तव्यम् इति वार्तिके भाष्ये स्थितम्। नाम सर्वजनशब्दादपि ठञ् प्रत्ययः खश्च प्रत्ययः तत्र समानाधिकरणत्वं यदि वर्तते सर्व अपि च जन इत्यनयोः पदयोः सामानाधिकरण्यं नाम एकार्थवृत्तित्वम् एवं खलु। सामानाधिकरण्यं यदि वर्तते तदा तत्र ठञ् प्रत्ययः खश्च वक्तव्यः इति महाभाष्ये उच्यते इति भावः। एवं खलु। तर्हि रूपद्वयं भविष्यति अत्र। तत्र सर्वे च ते जनाश्च सर्वजनाः तेभ्यः सर्वजनेभ्यः हितम् इत्यस्मिन् अर्थे सर्वजन इत्यस्मात् शब्दात् ठञ् प्रत्ययः तस्य स्थाने एकादेशः सर्वजन इका नकारोत्तरवर्ती यः अकारः तस्य लोपः भवति। सर्वजन इक आदिवृद्धिरपि भवति खलु। सार्वजन इक सार्वजनिक सुप्रत्ययः स्वस्य ऋत्विसर्गे सति सार्वजनिकः इति रूपं भवति तत्र सिद्धम्। एवमेव सर्वजनीनः इति रूपान्तरञ्च तत्र साध्यते खप्रत्ययपक्षे। खश्च इत्यपि उक्तं खलु। खश्च अतः ख प्रत्ययपक्षे तदेव प्राक्तनरीत्यैव तत्र विग्रहादिकं सर्वं सर्वजन इत्यस्मात् शब्दात् ख स्थाने ईनादेशः अलोपः
आदिवृद्धिप्रसङ्गः अत्र नास्ति निमित्ताभावात्। अतः सार्वजनीन सुप्रत्ययः सस्य ऋत्वे विसर्गे सति क्षन्तव्यः सार्व इति न सर्वजनीनः इति रूपं तत्र भवति सिद्धम्। एवं खलु। अग्रे कथयति। तत्र व्याख्याता किञ्चित् कथयन् अस्ति। तत्र सम्पादकः कथयन् अस्ति पादटिप्पण्यां फुट्नोट् मध्ये। तेन सर्वेषां जनाय सर्वसाधारणाय वेश्याजनाय हितः सर्वजनीयः इत्यादौ न सामानाधिकरण्यसत्येव इदं महाभाष्ये उक्तं वर्तते खलु। अतः असामानाधिकरण्यं यदि वर्तते सर्वेषां जनाय इत्येवं रीत्या तदा चेत् तर्हि तत्र ठञ् अपि च ख न भवति, अपि तु छप् प्रत्ययः एव भवति इति मन्तव्यम्। अस्तु, अयं विषयः मूलेनोक्तः न च व्याख्यात्रा चर्चितः, तथापि परन्तु व्याख्यात्रा महाभाष्यस्य पङ्क्तिः तत्र उद्धृता। अतः तेन अस्माकं स्पष्टता निश्चयेन तत्र जायेत यत् सामानाधिकरण्ये सत्येव नाम कर्मधारये एव एषापि व्यवस्था अस्ति। का? सर्वजनशब्दात् ठञ् अपि च खश्च भवति इति, नान्यथा। सम्यक् इति एतावान् विशेषः अस्मिन् वार्तिके भवति। अधुना अत्र अग्रिमं वार्तिकं पठ्यते। तच्च वर्तते एवं। महाजनाठ्ठञ् महाजनात् इति पञ्चमी विभक्तेः एकवचनं भवति। ततः परं ठञ् इति प्रथमाविभक्तेः एकवचनान्तं भवति। प्रकृते व्याख्याता कथयति वक्तव्येति शेषः, नाम वक्तव्यः कः वक्तव्यः ठञ् इति प्रत्ययः वक्तव्यः। कोऽर्थः? महाजन इति शब्दात् तत्र ठञ् प्रत्ययः वक्तव्यः, तस्मै हितम् इत्यस्मिन् अर्थे इति भावः। कथयति विश्वजनप्रसङ्गादिदं वार्तिकद्वयम् उपन्यस्तम्। विश्वजनशब्दः तत्र मूले पठितः, न मूलसूत्रे आत्मजन विश्वजन इति, तस्य प्रसङ्गात् एतद्वार्तिकद्वयमपि अत्र उक्तम्। यतः तत्र अर्थे समानता भवति, पुनः रूपकथने अपि किञ्चित् तत्र सामान्यं भवति इति कृत्वा एतद्वार्तिकद्वयम् अत्र उक्तं वर्तते। सम्यक्। आं, तर्हि तत्र महाजनादुपसङ्ख्यानम् इत्यत्र महाजनिकः इति रूपं साधितमेव खलु। तर्हि कथं विग्रहः? महाजनाय साधुः हितः, महाजनाय हितः यः सः महाजनिकः। तर्हि तत्र महाजन इत्यस्मात् शब्दात् ठञ् प्रत्ययः केन? एतेन वार्तिकेन महाजना ठञ् इकादेशः आदिवृद्धिः महाजन इक नकारोत्तरवर्ती यः अकारः तस्य लोपः महाजन इक महाजनिक प्रत्ययः सस्य ऋत्वे विसर्गे सति महाजनिकः इति रूपं तत्र भवति सिद्धम्। तदेव अग्रे कथयति। अत्र अग्रे इदानीम् अत्र अस्ति कश्चन विशिष्टः विचारः। एतावता अस्माभिः उदाहरणद्वयं दृष्टं। तन्नाम आत्मन्विश्वजन इति शब्दात् यदुदाहरणं सम्भवति इति शब्दात् खप्रत्यये पक्षे आत्मन् शब्दात् आत्मनीनं, विश्वजनशब्दात् विश्वजनीनम् इत्यादीनि रूपाणि कानिचन वार्तिकानि च दृष्टानि। इदानीं पुनः सूत्रं प्रति आगत्य कथयन् अस्ति
व्याख्याता अग्रे। नाम तृतीयः अंशः कः विशिष्टः? भोगोत्तरपदात् भोगोत्तरपदत्वमपि खलु अपेक्षितं। भोगोत्तरपदानां किम् उदाहरणं भवति तद्विषये अग्रे कथयन्नस्ति व्याख्याता, पश्यन्तु। अथ भोगोत्तरपदस्योदाहरति इति कथयति खलु। किं मातृभोगेण इति। अत्र विशिष्टः विचारः अस्ति, अतः अत्र किञ्चित् सावधानेन विचारः अयं श्रोतव्यः। कथयति मातृभोगाय हित इत्यर्थः। मातृभोगेण इत्यस्य अर्थः मातृभोगाय हितः इति व्याख्यात्र उच्यते। एवं खलु। ततः अग्रे पितृभोगिनः राजभोगिनः इति च। आदौ मातृभोगिनः इति अस्य रूपसिद्धिं पश्यामः। तत्र मातृभोग इति शब्दात् ख प्रत्ययः, मातृभोग ख आयने ईनीयः इत्यनेन ईनादेशः, मातृभोग ईन। गकारोत्तरवर्ती यः अकारः तस्य लोपः, यस्य चैत्यनेन मातृभोग ईन, मेलनेन मातृभोगीन। तदनन्तरं तत्र अणत्वं भवति। अट्कुवाङ्नं व्यवाय्यपि मातृभोगीण सुप्रत्ययः सस्य ऋत्वे सर्गति मातृभोगीणः इति रूपं सिद्धं भवति। एवं मूले उदाहरणं पश्यन्तु। पितृभोगीणः, अत्रापि पितृभोग इत्यस्मात् शब्दात् ख प्रत्ययः तस्मै हितम् इत्यस्मिन् अर्थे। अतः ईनादेशादिकं कृत्वा अत्रापि पितृभोगीन अणत्वं भवति, पितृभोगीण। अटकुपाङ्नं व्यवायेपि इत्यनेन अणत्वं भवति। पितृभोगीणः सुप्रत्ययः सस्य ऋत्वविसर्गे सति पितृभोगीणः इति रूपं भवति। अग्रे राजभोगीनः, राजभोग इत्यस्मात् शब्दात् ख प्रत्ययः तस्य इनादेशः भत्वात् राजभोग इत्यत्र गकारोत्तरवर्तिनः अकारस्य लोपः, राजभोग ईन, राजभोगीन। सुप्रत्ययः सस्य ऋत्वविसर्गे सति राजभोगीनः इति रूपं सिद्धं भवति। अत्र अस्माभिः णत्वं कर्तुं न शक्यते। कुतः? जकारेण व्यवधानम् अस्ति। अतः अट्कुवाङ्नं व्यवायेपि इत्यनेन प्रकृते जकारव्यवधाने सति जकारस्य च अट्कुवाङ्नुषु तत्र असत्वात् प्रकृते जकारव्यवधानेन णत्वं भवितुं नार्हति। अतः राजभोगीनः इत्येव तत्र भवति। अग्रे तत्र वार्तिकं पठ्यते। यद्यपि सद्यः मातृभोगीणः पितृभोगीणः इत्यादिषु णत्वं न स्यात् खलु। णत्वं वक्तव्यं चेत् केन वक्तव्यम्? अट्कुवाङ्नं व्यवायेपि इत्यनेन खलु वक्तव्यम्। तेन अत्र णत्वं भवितुं नार्हति। कुतः? समानपदत्वं नास्ति, असमानपदत्वं वर्तते। भिन्नं पदद्वयं वर्तते। मातृ इति पदं भिन्नं, भोग इति पदं भिन्नं, तस्मात् ख प्रत्ययः नाम समस्तपदम् अत्र वर्तते। खण्डपदत्वं नास्ति, खण्डपदत्वम् अत्र वर्तते, अखण्डपदत्वं नास्ति। एवं किल। तर्हि अखण्डपदत्वं नास्ति। एवं तर्हि अट्कुवाङ्नं व्यवायेपि इत्यनेन सूत्रेण
कथं वारणत्वं वक्तुं शक्यते मातृभोगीणः पितृभोगीणः इति प्रयोगद्वये इति जिज्ञासा जायते। एताञ्च जिज्ञासां वयं सद्यः बुद्धौ एव स्थापयामः, यतः अचिरेण अस्याः समाधानमत्र वक्ष्यते। अपि च भवन्तः स्मरेयुः तत्र शब्दाधिकारप्रकरणे अर्थात् षड्लिङ्गप्रकरणे तत्र व्याख्याता स्वयमेव कथयति स्म किं मातृभोगिणः इत्यत्र तृणत्वं तद्धिताधिकारे वक्ष्यामः। अट्कुप्माङ्गं व्यवायेऽपि इति सूत्रपठनवेलायामपि रामाणाम् इत्यस्य सिद्धिः यदा कृता आसीत् तदा किञ्च तत्र पद्दन्नो मासृन्नृषन् यूषन् दोषन् इत्यादि सूत्रपठनवेलायां यूषशब्दस्य यूषन्नादेशपक्षे द्वितीयाविभक्तेः बहुवचने यूष्णः इति रूपं यदा साध्यते अल्लोपो नः तत्रापि ततः परं तत्रापि तत्र रसाभ्यां नोणः समानपदे इति सूत्रं पठ्यते। तत्रापि एषा पङ्क्तिः अथवा अयं विषयः व्याख्यातः तत्र स्मारितः वर्तते। किं मातृभोगीण इत्यत्र अणत्वं तु तद्धिताधिकारे स्फुटीभविष्यति अथवा तत्र वक्ष्यामः। अतः तदधुना उच्यमानं वर्तते। अतः तस्य विषयस्य स्पष्टता इदानीं करिष्यते अस्माभिः। तर्हि सद्यः तदेव अत्र मातृभोगीणः पितृभोगीणः इत्यत्र अणत्वं कथम् इति एतां जिज्ञासां बुद्धौ स्थापयामः। अग्रिमं वार्तिकं पठित्वा स्पष्टता भविष्यति यत् अत्र णत्वं कथं। सम्यक्। आम्, आपत्तिः या प्रकटिता वर्तते सापि बुद्धौ नाम पूर्वपक्षः यः उपस्थापितः सोऽपि बुद्धौ स्थापनीयः। नाम अखण्डपदत्वं नास्ति, अतः अट्कुमाङ्गं व्यवायेऽपि इत्यनेन सूत्रेण कथं वा अत्र णत्वं वक्तुं शक्यते। एवं खलु। अतः तत्र अग्रिमं वार्तिकं यद् वर्तते तद् वार्तिकं पठित्वा तस्य विषयस्य स्फुटता स्पष्टता वा भविष्यति। वार्तिकम् एवं वर्तते। आचार्यादणत्वं च इति आचार्यात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। अणत्वं नणत्वम् अणत्वं च इति अव्ययपदं भवति। कोऽर्थः व्याख्यातारं पश्यन्तु कथयन्नस्ति। आचार्यशब्दात् परस्य भोगीनशब्दस्य नस्य णत्वाभावः वाच्यः इत्यर्थः। एवं खलु। आचार्यशब्दात् परतः खप्रत्ययान्तः भोगीन इति शब्दः, यद्यपि आचार्यभोग इत्यस्मात् खप्रत्ययः विधीयते, परन्तु स्पष्टतार्थं तत्र उच्यते आचार्यशब्दात् परतः भोगीन इति खप्रत्ययसहितः शब्दः यदा भवति तदा तत्र अणत्वं न वक्तव्यम्, अणत्वाभावः वक्तव्यः। एवं खलु। अणत्वं न भवति इति वक्तव्यम् इत्यर्थः। सम्यक्। अतः आचार्यभोगीन इत्येव प्रयोगः भवति। आचार्यभोगीणः इति णत्वयुक्तः प्रयोगस्तु न भवति इत्यर्थः। समीचीनं। तर्हि अत्रापि शङ्क्यते किं यत् समानपदत्वं नास्ति, अखण्डपदत्वं नास्ति, खण्डपदत्वम् अस्ति। अत्र तु समस्तपदं वर्तते। मातुः भोगः वा आचार्यस्य भोगः वा इत्येवं रीत्या यः कोऽपि समासः अत्र आश्रीयते समस्तपदादेव आचार्यभोग मातृभोग पितृभोग इत्यादिभ्यः समस्तपदेभ्यः एव तत्र खप्रत्ययः विधीयते। एवं खलु। तर्हि असमस्तपदत्वमेव अत्र नास्ति, अर्थात् खण्डपदत्वमेव अत्र यदि नास्ति तर्हि कथं वा तत्र अट्कुमाङ्गं व्यवायेऽपि इत्यनेन सूत्रेण णत्वम् उच्यते
इति शङ्का अत्रापि समाना एव वर्तते। तर्हि यदा अट्कुवाङ्नुं व्यवायेऽपि इत्यनेन सूत्रेण आचार्यभोगिन इत्यत्र णत्वस्य प्राप्तिरेव नास्ति, तर्हि किं तस्य निषेधेन इत्यपि भवति खलु। तस्य निषेधेन किं प्रयोजनं, कुतः निषेधः उच्यते, एवं खलु। तर्हि तद्विषये एव उच्यते अग्रे, पश्यन्तु। न च असमानपदस्थत्वादेव अत्र णत्वस्य अप्रसक्तेः तन्निषेधो व्यर्थिति वाच्यम्। यद् अत्र तु समानपदत्वमेव नास्ति भोः, अखण्डपदत्वमेव नास्ति इति कृत्वा णत्वस्य प्रसक्तिरेव न भवति, प्राप्तिरेव न भवति। अतः तन्निषेधः, तस्य निषेधः व्यर्थः खलु इति न वक्तव्यम्। कथयति किं, मातृभोगीण इत्यादौ णत्वज्ञापनार्थम्। नाम एतद् वार्तिकं यदारब्धम्, एतेन निषेधेन किं ज्ञाप्यते, नाम आचार्यभोगीन इत्यत्र णत्वं न भवतु, परन्तु भोगीन शब्दे परतः एतम् एकं शब्दं विहाय, आचार्यभोगीन इति शब्दं विहाय अन्ये ये शब्दाः वर्तन्ते, मातृभोगीन पितृभोगीन इत्यादयः, अथवा ते शब्दाः येषु णत्वस्य योग्यता अथवा प्राप्तिः भवितुम् अर्हति सति खण्डपदत्वे अपि निमित्तनैमित्तिकयोः मध्ये तत्र अट्कुवाङ्नुंभिः व्यवधानम् अट्कुवाङ्नुंभिः एव व्यवधानं कृतं वर्तते, परन्तु खण्डपदत्वम् अस्ति, अखण्डपदत्वं नास्ति, अङ्गीकुर्मः। परन्तु तत्र सर्वत्रापि णत्वं भवतु, यत्र भोगीनशब्दः परतः वर्तते, मातृशब्दात् पितृशब्दात् अथवा तादृशात् शब्दात् यस्मिन् शब्दे यस्य समस्तपदस्य पूर्वपदे निमित्तं किमपि अस्ति, तर्हि रेफः, षकारः, नकारश्च एते त्रयः वर्णाः एव निमित्तभूताः खलु वर्तन्ते नकारस्य णकारादेशं कर्तुं, वा न वा? तर्हि अयं निषेधः व्यर्थः सन् एतमेव विषयं ज्ञापयति। नाम आचार्यभोगीन इत्यत्र णत्वं न, इतरत्र सर्वत्रापि णत्वं भवतु। खण्डपदत्वे सत्यपि अट्कुवाङ्नुं व्यवाये एवम् अट्कुवाङ्नुं व्यवायेपि इत्यनेन णत्वं भवतु। एतज्ज्ञापनाय एव अयं निषेधः अत्र आरब्धः वर्तते, अन्यथा अयं निषेधः एव व्यर्थः स्यात्। अतः एतन्निषेधः आरम्भसामर्थ्यात् अथवा एतन्निषेधसामर्थ्यादेव तत्र मातृभोगिनः पितृभोगिनः इत्यत्र खण्डपदत्वेपि अट्कुवाङ्नुं व्यवायेपि इत्यनेन णत्वं भवति, केवलमत्र न तु अन्यत्रापि। अन्यत्र तु अट्कुवाङ्नुं व्यवायेपि इत्यस्य कृते रामेण रामाणाम् इति अखण्डपदमेव अपेक्षितं। सम्यक्। अतः विशिष्टा काचित् व्यवस्था बलात् एषा साध्यते अत्र। अयं निषेधारम्भे एव ज्ञापकः भवति, अन्यथा वैयर्थ्यम् अस्य स्यात्। वैयर्थ्यं तु नास्ति। आचार्यभोगिन इत्यत्र एव णत्वस्य निषेधः, णत्वस्य अप्राप्तिः। इतरत्र सर्वत्रापि भोगीन इति शब्दे परतः मातृभोगिनः पितृभोगिनः इत्यादिषु णत्वं भवतु इति, तदर्थम् अयं निषेधः चरितार्थो भवति अथवा सत्प्रयोजनकः भवति इति भावः। सम्यक्। एतच्च समग्रम् अपि विवरणम् अस्माभिः
तदेव यूषणः इति शब्दसिद्धिवेलायां यत्र व्याख्यात्रा उक्तं यत् मातृभोगिनः इत्यत्र णत्वं तु तद्धिताधिकारे स्पष्टी भविष्यति, तत्रापि विस्तरेण एवमेव एतद्वार्तिकस्मरणपूर्वकम् अस्माभिः अयं विषयः उक्तः आसीत्। भवन्तः श्रोतारः यदि क्रमेण शृण्वन्तः एतं पाठं स्युः तर्हि निश्चयेन स्मरेयुः। तत्र अयं विषयः अस्माभिः स्पष्टः कृतः आसीत्। पुनः इदानीं मूले साक्षात् अस्य विषयस्य उपस्थितिः जाता वर्तते इति कृत्वा अधुनापि तत्र अयं विषयः व्याख्यातुः अनुसारं मूलानुसारं च अस्माभिः अत्र सरलीकृत्य व्याख्यातुं यत्तम्। समीचीनम्। अयं च कश्चन विशेषः एतत् सूत्रगतः अत्र भवति। इदानीम् अग्रिमं सूत्रमत्र पठ्यते। तच्च वर्तते एवम्। सर्वपुरुषाभ्याम् अणढयम् इति सूत्रे द्वे पदे स्तः। सर्वपुरुषाभ्याम् इति एकं, पञ्चमी विभक्तेः द्विवचनान्तं च तद् भवति। अणढयम् इति च अपरं पदं भवति। समीचीनम्। तत्र अणढयम् इति प्रथमान्तं भवति, प्रथमाविभक्तेः द्विवचनान्तं भवति। प्रथमस्य न उभयत्रापि यत्र समासः कर्तव्यः, नाम समासविग्रहः कर्तव्यः। तत्र सर्वश्च पुरुषश्च, सर्वपुरुषौ ताभ्यां सर्वपुरुषाभ्याम् इतरेतरयोगद्वन्द्वः भवति। अणढयम्, अणश्च ढञ्च अणढयम्, अत्रापि इतरेतरयोगद्वन्द्वः भवति। समीचीनम्। प्रकृते तत्र तस्मै हितम् इत्यनुवर्तते, प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इति च अनुवर्तते। प्रकृते यथासङ्ख्यमनुदेशसमानाम् इति परिभाषायाः अपि उपस्थितिः वर्तते। कुतः? यतः याभ्यां प्रत्ययौ विधातव्यौ तौ अपि द्वौ स्तः, सर्व इति शब्दः अपि च पुरुष इति शब्दः। यौ च अत्र प्रत्ययौ विधातव्यौ तौ अपि द्वौ एव स्तः, अणप्रत्ययः ढञ् इति च प्रत्ययः। समीचीनम्। तत्र सूत्रार्थः उच्यते सर्वपुरुष आभ्यां चतुर्थ्यन्ताभ्यां, सर्व इत्यस्मात् शब्दात् पुरुष इति शब्दात् च तत्र कीदृशात् चतुर्थ्यन्तात् च, यतः तस्मै हितम् इति अनुवर्तते, हितयोगे चतुर्थी भवति, तदर्थार्थबहिर्हितसूत्रक्षितैः अतः कृत्वा। क्रमात् इत्यर्थः कुतः लब्धः? यथासङ्ख्यमनुदेशसमानाम् इति परिभाषाबलात्। एवं खलु। अणढयं स्तः, नाम अणप्रत्ययः ढञ् प्रत्ययश्च भवति इत्यर्थः, तस्मै हितम् इत्यस्मिन् अर्थे। समीचीनम्। अत्र केचन विशिष्टाः विचाराः वर्तन्ते, अर्थगताः, अतः अवधानेन श्रोतव्याः। तत्र कथयति अग्रे, वार्तिकमस्ति, सर्वशब्दविषये आदौ विशेषः वार्तिकेन उच्यमानः वर्तते, ततः परमेव उदाहरणचर्चा भविष्यति। किं कथ्यते इति चेत् सर्वाण्णो वेति वक्तव्यम्। तत्र सर्वात् इति पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। अणः इति प्रथमान्तं भवति, वा इति अव्ययम्, इति अव्ययं, वक्तव्यम् इति च प्रथमान्तं। सम्यक्। नाम यथासङ्ख्यपरिभाषया सर्व इत्यस्मात् शब्दात् अणप्रत्ययः भवति इति खलु अर्थः ज्ञातः। सः अणप्रत्ययः सर्व इत्यस्मात् शब्दात् विकल्पेन भवतु। तर्हि विकल्पेन भवतु नाम पक्षद्वयम् उपस्थितं भवति।
तर्हि अपरस्मिन् पक्षे कः प्रत्ययः इति चेत् औत्सर्गिकः। सः कः अत्र इति चेत् छप् प्रत्ययः। अतः एव तत्र व्याख्याता कथयति आम् अस्तु, व्याख्यायां तु भिन्नः विचारः। वार्तिकस्य अर्थः अस्माभिः ज्ञातः एव स्यात् एतावता इति चिन्तयामि। अर्थात् सर्व इत्यस्मात् शब्दात् णप्रत्ययः विकल्पेन भवतु इति। अपरस्मिन् पक्षे नाम एकस्मिन् पक्षे एव णप्रत्ययः, अपरस्मिन् पक्षे तु औत्सर्गिकः छप् प्रत्ययो भवतु इति अर्थः। समीचीनम्। अतः प्रत्ययद्वयम् अत्र भविष्यति, णप्रत्ययोऽपि छप् प्रत्ययोऽपि। तत्र व्याख्याता कञ्चन विषयं कथयन्नस्ति, पश्यन्तु। अत्र सर्वशब्दस्य स्वरूपपरत्वां न सर्वनामकार्यम्। किमर्थमिदमुक्तम्? यतोहि सर्व इति शब्दः यः, सः सर्वादिगणे पठ्यते किल। कथं सर्वात् इत्युक्तं? सर्वात् णो वक्तव्यं, सन्धिवशात् तत्र मध्ये णकारः श्रूयते। कथमेवमुक्तं वा न वा? सर्वस्मात् णो वक्तव्यम् इति खलु वक्तव्यम्, एवं किल। स्मादादेशः भवेत् खलु। अतः तत् इति शङ्कायां जातायामेव कथयति। अत्र सर्वशब्दस्य स्वरूपपरत्वं नाम सर्वशब्दस्य स्वकीयं रूपम् अत्र गृहीतं वर्तते निर्देशार्थं, न तु अत्र सर्वशब्दस्य अर्थः गृहीतः वर्तते। अर्थः न गृहीतः इति कृत्वा सर्वनामसंज्ञा न भवति, सर्वनामसंज्ञा नास्ति इति कृत्वा सर्वनामसंज्ञाश्रितं कार्यमपि अत्र न भवति, अथवा सर्वनामसंज्ञानिमित्तकं कार्यमपि अत्र न भवति, वा न वा? अतः प्रकृते स्मादादेशः अपि ङसि इत्यस्य स्थाने न भवति। अतः तत्र सर्वात् इति प्रयोगः उच्यते इति भावः। सम्यक्। ततः कथयति अग्रे, पश्यन्तु। उदाहरणं यच्छति मूले। सर्वस्मै हितं सार्वं सर्वीयं। तर्हि सर्वस्मै हितम् इति विग्रहे सति सर्व इत्यस्मात् शब्दात् णप्रत्यये सति आदिवृद्धौ अलोपे च सति सार्व सु अम्पूर्वरूपं च तत्र कृत्वा सार्वम् इति रूपं सिद्धं भवति। पक्षे यतः वार्तिककृता उक्तं विकल्पेन इति भवतु इति कृत्वा पक्षे छप् प्रत्ययोऽपि भवति। तस्य ईयादेशः सर्व ईया सर्वीया अलोपादिकं विधाय ततः सुप्रत्ययः अम् पूर्वरूपं च विधाय सर्वीयम् इति रूपं तत्र भवति सिद्धं। समीचीनम्। इति एतावान् विशेषः सर्वशब्दविषये अत्र वर्तते। इदानीं पुरुषशब्दात् ढञ् प्रत्ययः इत्युक्तं खलु, तत्रापि विशेषः उच्यमानः वर्तते। तत्र हितम् इत्येव न, अन्येपि अर्थाः उच्यमानाः वर्तन्ते। पूर्वं सर्वशब्दात् हितार्थः एव, नाम तस्मै हितम् इत्यस्मिन्नेव, परन्तु प्रत्ययद्वयम् उक्तं। किम्? णप्रत्ययः छप् प्रत्ययश्च। णप्रत्ययः विकल्पेन उक्तः। इदानीं तत्र पुरुषशब्दात् ढञ् प्रत्ययः एव, परन्तु अर्थाः भिन्नाः वर्तन्ते। ते अर्थाः च अधुना अस्माभिः अत्र अवलोक्यन्ते। वार्तिकं वर्तते। पुरुषाद्वधविकारसमूहतेन कृतेषु इति। तत्र पुरुषात् इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति।
अग्रे वधविकारसमूहतेन कृतेषु इति भवति। एवं खलु। तत्र विग्रहः कथम् इति चेत् वधञ्च विकारश्च समूहश्च तेन कृतञ्च। वधविकारसमूहतेन कृतानि तेषु वधविकारसमूहतेन कृतेषु इति द्वितीयस्य पदस्य विग्रहः उक्तः। व्याख्याता कथयति वार्तिकमिदं नाम इदं वार्तिकं भवति। कथयति पुरुषशब्दात् वधादिष्वेवार्थेषु नाम वधादयः ये अर्थाः अत्र परिगणिताः वर्तन्ते वार्तिके तेषु एव अर्थेषु ढञ् स्यात् न हितार्थे इत्यर्थः। पश्यन्तु एवं खलु। तस्मै हितम् हितार्थे अत्र न भवति। पुरुषशब्दात् ढञ् प्रत्ययः भिन्नेषु एव अर्थेषु ते च अर्थाः वार्तिके परिगण्यन्ते, अस्माभिः पठिताः दृष्टाश्च। एवं किल। इति वार्तिकस्य अर्थः। क्रमशः उदाहरणानि तस्मिन् अर्थे तु अस्माभिः द्रष्टव्यानि वर्तन्ते। तानि च वयं द्रक्ष्यामः। समीचीनम्। अग्रे अत्रापि कश्चन विशिष्टः विचारः वर्तते समासगतः। नाम वार्तिके यः समासः उच्यमानः वर्तते तद्विषयकः विशिष्टः विचारः वर्तते अत्रापि। अतः तद्विषये कथयन्नस्ति। किं कथयति तत् पश्यन्तु। ननु तेन कृतम् इति समुदायस्य असुबन्तत्वात् कथं समासे निवेशः वा न वा। तेन कृतं वर्तते। तेन कृतम् इति पदद्वयं पृथक् पृथक् वर्तते। तर्हि तत्र उच्यते तेन कृतमिति पदद्वयात्मकः यः समुदायः वर्तते तस्य तु सुबन्तत्वं नास्ति खलु वा न वा। अत्र इतरेतरयोगद्वन्द्वः एव खलु आश्रितः। इतरेतरयोगद्वन्द्वे अपि अनेकं सुबन्तं खलु समस्यते। यथा बहुव्रीहौ समस्यते तच्च अस्माभिः समासप्रकरणे स्फुटीकृतम्। एवं किल। तर्हि तेन इति एकं पृथक् सुबन्तं वर्तते। तृतीयायां टा इति सुबन्तं यद्भवति तदन्तं वर्तते। कृतम् इति पृथक् सुबन्तं वर्तते। एवं किल। तर्हि तेन कृतम् इति पृथक् पृथक् सुबन्तद्वयं वर्तते। पृथक् पृथक् सुबन्तद्वयस्य अयं समुदायः सुबन्तत्वं न भजते। पृथक् पृथक् पदद्वयमपि सुबन्तत्वं भजते, सत्यं तदङ्गीक्रियते। परन्तु उभयोः यः समुदायः यः वार्तिके दृश्यमानः वर्तते तेन कृतेषु इति तस्य समुदाय नाम द्वयोः समुदायस्य तु सुबन्तत्वं नास्ति खलु। तदेव कथयति असुबन्तत्वात् नाम समुदायस्य अस्य सुबन्तत्वं नास्ति इति कृत्वा कथं समासे निवेशः। समासे कथं निवेशः क्रियमाणः वर्तते एवं खलु। कथं तत्र समूहतेन कृते नाम समूहतेन कृतेषु इति तेन इति तृतीयान्तं वर्तते। एवं खलु। तर्हि तस्य कथम् अत्र समासे निवेशः क्रियमाणः वर्तते। एवं तु समासपरिपाटी नास्ति खलु। इत्यतः भाष्येति। सम्यक्। भाष्ये किं तत्सर्वं वयम् अपि च कथम् अस्य पक्षस्य पूर्वपक्षस्य समाधानं तत्सर्वं वयम् अग्रिमे पाठे पठिष्यामः। जिज्ञासा या उपस्थापिता पूर्वपक्षः यः उपस्थापितः तं वयं बुद्धौ स्थापयेम। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च
तत्र तद्धितेषु छयद्विधिप्रकरणस्यास्य तृतीयः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।